एकदा कश्चन महाराजः आसीत्। सः महान् धार्मिकः महाभक्तः च आसीत्। शास्त्रविचारेषु तस्य महती रुचिः आसीत्। तस्य आस्थाने अनेकाः विद्वांसः पण्डिताः वेदवेदाङ्गपारङ्गताः शास्त्रकोविदाश्च सदा विराजमानाः सन्ति। तस्य प्रासादे नित्यं केषुचित् दैविकविषयेषु चर्चा भवति। तदापि सः राजा कस्मिंश्चित् विषये न्यूनताम् अनुभवति, सर्वदा दुःखितो भवति च। अतः कियत् पठति चेदपि पर्याप्तमिति न भासते स्म। कियतीं चर्चां करोति चेदपि सः न तृप्यति। कियन्ति शास्त्राणि शृणोति चेदपि सः पूर्णतया न सन्तुष्टः आसीत्। सः आध्यात्मिकज्ञानस्य साधनायाश्च विषये बहु संशयैः व्याकुलः भवति। आस्थाने कोऽपि विद्वान् नासीत् यः तान् संशयान् सम्पूर्णतया दूरीकर्तुं तदनुसारम् उपदेशं दातुं च शक्नोति। तेन बहुधा चिन्तितं यत् कथं स्वकीयाः संशयाः स्पष्टीकरणीयाः। राज्ञः आस्थाने एकः महान् विद्वान् आसीत् यः राजवंशस्य पुरोहितः आसीत्। सः शास्त्रविचारणे महान् निपुणः आसीत्। सः स्वतर्कशक्त्या प्रतिद्वन्द्विनः केषुचित् निमिषेषु एव पराजेतुं शक्नोति। तस्मिन् पाण्डित्यप्रकर्षः गोचरीभवति, तथापि अनुभवहीनः आसीत्। सः वाग्मी अस्ति, किन्तु यद्वदति तदाचरणे नास्ति। राजा एतद् न जानाति स्म, अतः सः पुरोहितः अवश्यमेव यं किमपि संशयं निवारयितुं शक्नोति इति राजा चिन्तितवान्। राजा तं पुरोहितम् एकान्ते आहूय उक्तवान् यत् पण्डितोत्तम, त्रयः संशयाः मां चिरकालात् पीडयन्तः सन्ति। मम प्रश्नानाम् उत्तरं प्राप्तुम् अहं बहून् ग्रन्थान् परिशीलितवान्, बहून् जनान् पृष्टवान् च, किन्तु कृतकृत्यः न अभवम्। अतः ग्रन्थपरिशीलनं कृत्वा अथवा कमपि पृष्ट्वा मम संशयस्य निवारणं कुरु। एतदर्थं ते 6 मासकालं ददामि। मम प्रश्नाः एवं सन्ति। ईश्वरः कुत्र अस्ति? ईश्वरः कुत्र पश्यति? ईश्वरः किं करोति? राज्ञः वचनानि श्रुत्वा सः पुरोहितः भयकम्पितः अभवत्। सः वाचा वेदान्ती एव, किन्तु अनुभवशीलः न। सः शास्त्रपण्डितः एव, किन्तु तस्मिन् शास्त्रानुभूतिः नासीत्। तेषां प्रश्नानां समाधानं दातुं ब्रह्मज्ञानी एव समर्थः, अल्पशास्त्रज्ञः न शक्नोति। अतः पुरोहितः भग्नहृदयेन गृहं गत्वा भोजनपानं च त्यक्त्वा दुःखेन कालं यापयति स्म। 14-वर्षीयः कश्चन गोपालकः पुरोहितस्य गृहे पशुपालनं करोति स्म। सः सदा देवनामस्मरणं कुर्वन् सकलानि कार्याणि करोति स्म। पूर्वजन्मकृतपुण्येन नित्यदेवनामस्मरणेन च तस्मिन् किञ्चित् आत्मज्ञानं वर्तते। एकस्मिन् दिने
विषादग्रस्तं स्वामिनं दृष्ट्वा तम् उपसृत्य विनयेन भवतः दुःखस्य कारणं किम्? इति पृष्टवान्। पुरोहितः विषयं विशदीकृतवान्। तदा गोपालकः प्रत्युक्तवान्, एतस्य विषये चिन्ता मा करोतु। षण्मासानन्तरं भवान् मह्यम् एकं पत्रं ददातु। तस्मिन् पत्रे एवं लिखतु, अहं व्यक्तिगतरूपेण उपस्थितः भवितुम् असमर्थः अस्मि। अतः अहं मम पक्षतः एतं बालकं प्रेषयामि। अहं तत् पत्रेण सह राजास्थानं गत्वा राज्ञः प्रश्नानाम् उत्तरं दास्यामि। इति प्रियवचनानि श्रुत्वा पुरोहितः सन्तुष्टः जातः। षण्मासाः एकक्षणमिव अयान्। समयः आसन्नः। राज्यस्य चतुर्भ्यः दिग्भ्यः आध्यात्मिकविषयजिज्ञासवः आहूताः सन्ति। जनाः नानादिग्भ्यः समागताः। सर्वे उत्सुकतया प्रतीक्ष्यन्ते। गोपालकः राजास्थानं गत्वा राज्ञे पुरोहितेन दत्तं पत्रं दर्शितवान्। राजा तं बालकम् आहूतवान्। प्रथमतया गोपालकः राजानम् उद्दिश्य उक्तवान् यत् हे राजन्, लोके एकं गुरुशिष्यसाम्प्रदायिकमस्ति यत् गुरुणा उन्नतासने उपस्थातव्यं, शिष्येण विनयेन भक्तिभावेन च उपस्थातव्यं। पाठयन् अहं गुरुः अस्मि, पठन् त्वं तु शिष्यः असि। अतः सिंहासनं त्यक्त्वा अधः तिष्ठ। गोपालकस्य वचनेन राजा सहमतः अभवत्। सः गोपालकः सिंहासनम् आरूढवान्। राजा विनयेन भक्तिभावेन च अधः तिष्ठवान्। गोपालकः एकं तैलदीपं, चषकपरिमितं दुग्धं च अपेक्षितवान्। गोपालकेन अपेक्षितानि वस्तूनि आनीतानि। राजा प्रथमं प्रश्नं पृष्टवान्। ईश्वरः कुत्र अस्ति? गोपालकः राज्ञे दुग्धचषकं दत्त्वा अपृच्छत्। राजन्, अस्मिन् दुग्धे नवनीतं कुत्र अस्ति? राजा प्रत्युत्तरं दत्तवान् यत् अनीतं क्षीरे समम् आक्रान्तं भवति। तदा गोपालकः तथैव देवः सर्वभूतेषु सर्वत्र च निगूढः वर्तते इति अवदत्। गोपालबालकस्य उत्तरं श्रुत्वा सन्तुष्टः राजा द्वितीयं प्रश्नं पृष्टवान्। ईश्वरः कुत्र पश्यति? गोपालकः राज्ञे प्रज्वलन् दीपं दर्शयित्वा अपृच्छत्। राजन्, तस्य दीपस्य प्रकाशः कस्यां दिशि प्रसरति? राजा प्रत्युत्तरं दत्तवान् यत् दीपस्य प्रकाशः सर्वासु दिक्षु प्रसरति इति। तदा गोपालकः तथैव देवः सर्वत्र भूत्वा सर्वान् प्राणिनः सदा समदृष्ट्या पश्यति इति प्रत्युक्तवान्। तदा सन्तुष्टः राजा तृतीयं प्रश्नं पृष्टवान्। ईश्वरः किं करोति? गोपालकः अवदत् यत् राजन्, ईश्वरः किं करोतीति अस्मिन् समये एव भवान् पश्यति किल? ईश्वरः समर्थताम् अनुसृत्य एकं मनुष्यं सिंहासने, अपरं मनुष्यम् अधः स्थापयति। इत्युक्ते देवः सदा सर्वान् समदृष्ट्या पालयति, अपि च धर्मपालनं करोति। गोपालकः अवदत् ईश्वरः सर्वशक्तिमान् अस्ति, सः सर्वज्ञः।
यत्किमपि पुराकाले अभवत् इदानीं भवति, श्वः भविष्यति। एतत् सर्वम् ईश्वरः जानाति। ईश्वरः सर्वव्यापी। सः सर्वत्र सर्वदा धर्मरूपेण वर्तते। अतः सदा धर्मम् आचरेत्। गोपालकेन उक्तानि उत्तराणि श्रुत्वा सभासदस्याः वयं धन्याः स्मः इत्युक्त्वा ततः निर्गताः। राजा गोपालकाय आनन्देन अभिनन्दनानि दत्त्वा समुचितसत्कारं कृतवान्। घृतमिव पयसि निगूढं भूते भूते च वसति विज्ञानं सततं मनसि मन्थयितव्यं मनो मन्थानभूतेन। ईश्वरः प्रत्येकस्य जीवस्य हृदये निवसति। यथा घृतं दुग्धे निगूढं भवति। ब्रह्मप्राप्त्यर्थं सततं साधनां कुर्यात्। यथा घृतप्राप्त्यर्थं क्षीरं मथ्यते।